अष्टाङ्गहृदयं सूत्रस्थानम् अष्टमोऽध्यायः मात्राशितीयः। अथातो मात्राशितीयमध्यायं व्याख्यास्यामः इति स्माहुरात्रेयादयो महर्षयः। मात्राशि सर्वकालं स्यान्मात्राह्यग्नेः प्रवर्तिका, मात्रान् द्रव्याण्यपेक्षन्ते गुरूण्यपि लघून्यपि। गुरूणामर्धसौहित्यं लघूनान्नातितृप्तता, मात्राप्रमाणं निर्दिष्टं सुखं यावद्विजीर्यति। भोजनं हीनमात्रन्तु न बलोपचय ओजसे, सर्वेषां वातरोगाणां हेतुताय च प्रपद्यते। अतिमात्रं त्वशनं त्रीनपि दोषान् प्रकोपयेत्, पीड्यमाना हि वाताद्या युगपत्तेन कोपिताः। आमेनान्नेन दुष्टेन तदेवाविश्य कुर्वते, विष्टम्भयन्तो लसकै चावयन्तो विसूचिकाम्। अधरोत्तरमार्गाभ्यां सहसैवाजितात्मनः, प्रयातिनोर्ध्वन्नाधस्तादाहारो न च पच्यते। आमाशये लसीभूतस्तेन सोलसकः स्मृतः, विविधैर्वेदनोद्भेदैर्वाय्वादिभृशकोपतः। सूचीभिरिव गात्राणि विद्यतीति विसूचिका, तत्र शूलभ्रमाणाः कम्पस्तम्भादयो नीलात्। पित्ताज्वरातिसारान्तर्दाहतृट्प्रलयादयः, कफाच्छर्द्यङ्गगुरुता वाक्सङ्गष्ठीवनादयः। विशेषात् दुर्बलस्याल्पवह्नेर्वेगविधारिणः, पीडितं मारुतेनान्नं श्लेष्मणा रुद्धमन्तरा। अलसंक्षोभितं दोषैः शल्यत्वेनैव संस्थितं, शूलादीन् कुरुते तीव्रांश्छर्दति सारवर्जितान्। सोलसः अत्यर्थदुष्टास्तु दोषा दुष्टामबद्धखाः, यान्तस्तिर्यक्तनुं सर्वान् दण्डवत् स्तम्भयन्ति चेत्। दण्डकालसकं नाम तन्त्यजेदाशुकारिणं, विरुद्धाध्यशनाजीर्णशीलिनो विषलक्षणम्। आमदोषं महाघोरं वर्जयेद्विषसंज्ञकं, विषरूपाशुकारित्वाद्विरुद्धोपक्रमत्वतः। अथाममलसीभूतं साध्यं त्वरितमुल्लिखेत्, पीत्वा सोग्रापटुफलं वार्युष्णं योजयेत्ततः। स्वेदनं फलवर्ती च मलवातानुलोमनीं, नाम्यमानानि चाङ्गानि वृषं स्विन्नानि वेष्टयेत्। विसूच्यामतिवृद्धायां पार्ष्ण्योर्दाहः प्रशस्यते, तदहश्चोपवास्यैनौ विरिक्तवदुपाचरेत्। तीव्रार्तिरपि नाजीर्णी पिबेच्छूलघ्नमौषधम्, आमसन्नो नलो नालं पक्तुं दोषौषधाशनम्। निहन्यादपि चैतेषां विभ्रमः सहसातुरं, जीर्णाशने तु भैषज्यं युञ्जात् स्तब्धगुरूदरे। दोषशेषस्य पाकार्थमग्नेः सन्धुक्षणाय च, शान्तिरामविकाराणां भवति त्वपतर्पणात्। त्रिविधं त्रिविधे दोषे तत्समीक्ष्य प्रयोजयेत्, तत्राल्पे लङ्घनं पथ्यं मध्ये लङ्घनपाचनम्। प्रभूते शोधनं तद्धि मूलादुन्मूलयेन्मलान्, एवमन्यानपि व्याधीन् स्वनिदानविपर्ययात्। चिकित्सेदनुबन्धे तु सति हेतुविपर्ययं, त्यक्त्वा यथा यथं वैद्यो युञ्जाद्व्याधिविपर्ययम्। तदर्थकारी वा पक्वे दोषे त्विद्धे च पावके, हितमभ्यञ्जनस्नेहपानबस्त्यादियुक्तितः। अजीर्णै च कफादामन् तत्र शोफोक्षिगण्डयोः, सद्यो भुक्त इवोद्गारः प्रसेकोत्क्लेशगौरवम्। विष्टब्धमनिलाच्छूलविबन्धाद्मानसादकृत्, पित्ताद्विदग्धं तृण्मोह भ्रमाम्लोद्गारदाहवत्। लङ्घनं कार्यमामे तु विष्टब्धे स्वेदनं भृशं, विदग्धे वमनै यद्वा यथावस्थं हितं भवेत्। गरीयसो भवेल्लीनादामादेव विलम्बिका, कफवातानुबद्धामलिङ्गा तत्समसाधना। अश्रद्धा हृद्व्यथा शुद्धेऽप्युद्गारे रसशेषतः, शयितकिञ्चिदेवात्र सर्वश्चानाशितो दिवा। स्वप्यादजीर्णी संजात बुभुक्षोद्यान्मितं लघु, विबन्धोऽतिप्रवृत्तिर्वा ग्लानिर्मारुतमूढता।
अजीर्णलिङ्गं सामान्यं विष्टम्भो गौरवं भ्रमः न चातिमात्रमेवान्नमामदोषाय केवलम् द्विष्टविष्टम्भिदग्धाम गुरुरूक्षहिमाशुचि विदाहि शुष्कमत्यम्बुप्लुतै चान्नं जीर्यति उपतप्तेन भुक्तै च शोकक्रोधक्षुदादिभिः मिश्रं पथ्यमपथ्यै च भुक्तं समशनं मतम् विद्यादध्यशनं भूयो भुक्तस्योपरि भोजनम् अकाले बहुचाल्पं वा भुक्तन्तु विषमाशनम् त्रीण्यप्येतानि मृत्युं वा घोरान् व्याधीन् सृजन्ति वा काले सात्म्यं शुचिहितं स्निग्धोष्णं लघुतन्मनाः षड्रसं मधुरप्रायन् नातिद्रुतविलम्बितं स्नातः क्षुद्वान् विविक्तस्थो धौतपादकराननः तर्पयित्वा पितॄन् देवान् अतिथीन् बालकान् गुरून् प्रत्यवेक्ष तिरश्चोऽपि प्रतिपन्नपरिग्रहान् समीक्ष्य सम्यगात्मानमनिन्दन्नब्रुवन् द्रवम् इष्टमिष्टैः सहाश्नीयाच्छुचिभक्तजनाहृतं भोजनं तृणकेशादिजुष्टमुष्णीकृतं पुनः शाकावरान्नभूयिष्ठमत्युष्णलवणं त्यजेत् किलाटदधिकूचीका क्षारशुक्ताममूलकं कृशशुष्कवराहाविगोमत्स्यमहिषामिषं माषनिष्पावशालूकबिसपिष्टविरूढकं शुष्कशाकानि यवकान् फाणितञ्च न शीलयेत् शीलयेच्छालिगोधूमयवषष्टिकजाङ्गलं सुनिषण्णकजीवन्ती बालमूलकवास्तुकम् पथ्यामलकमृद्वीकापटोलीमुद्गशर्कराः घृतदिव्योदकक्षीरक्षौद्रदाडिमसैन्धवम् त्रिफलां मधुसर्पिर्भ्यान्निशि नेत्रबलाय च स्वास्थ्यानुवृत्तिकृद्यच्च रोगोच्छेदकरञ्च यत् विसेक्षुमोचचोचाम्रमोदकोत्कारिकादिकम् अद्याद्रव्यं गुरुस्निग्धं स्वादुमन्दं स्थिरं पुरः विपरीतमतश्चान्ते मध्येम्ललवणोत्कटम् अन्नेन कुक्षेर्द्वावंशौ पानेनैकं प्रपूरयेत् आश्रयं पवनादीनां चतुर्थमवशेषयेत् अनुपानं हिमं वारि यवगोधूमयोर्हितं दध्निमध्ये विषे क्षौद्रे कोष्णं पिष्टमयेषु तु शाकमुद्गादिविकृतौ मस्तु तक्राम्लकाञ्जिकम् सुराकृशानां पुष्ट्यर्थं स्थूलानां तु मधूदकं शोषे मांसरसो मद्यं मांसे स्वल्पे च पावके व्याध्यौषधाध्वभाष्यस्त्रीलङ्घनातपकर्मभिः क्षीणे वृद्धे च बाले च पयः पथ्यं यथामृतम् विपरीतं यदन्नस्य गुणैः स्यादविरोधि च अनुपानं समासेन सर्वदा तत्प्रशस्यते अनुपानं करोत्यूर्जां तृप्तिं व्याप्तिं दृढाङ्गताम् अन्नसङ्घातशैथिल्यविक्लित्तिजरणानि च नोर्ध्वजतृगदश्वासकासोरः क्षतपीनसे गीतभाष्यप्रसङ्गे च स्वरभेदे च तद्धितम् प्रक्लिन्नदेहमेहाक्षि गलरोगव्रणातुराः पानं त्यजेयुः सर्वश्च भाष्याध्वशयनं त्यजेत् पीत्वा भुक्त्वा तपं वह्निं यानं प्लवनवाहनं प्रसृष्टे विण्मूत्रे हृदि सुविमले दोषे स्वपथगे विशुद्धे चोद्गारे क्षुदुपगमने वातेऽनुसरति तथाग्नावुद्रिक्ते विशदकरणे देहे च सुलघौ प्रयोजिताहारं विधिनियमितं कालः सहिमतः इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने मात्राशितीयो नाम 8मोऽध्यायः।